त्रिसप्तसमिद्धकृताः देवा यज्ञं तन्वानाः अभग्नं पुरुषं पशुं तमयज्ञं बर्हिषे प्रोक्षं पुरुषं जातमग्रतः तेन देवाय जन्त साध्या ऋषयश्च ये तस्माज्ञा सर्वतः वृचस्सामान्य जन्निरे छन्दागु जन्निरे तस्मादजायत तस्मादस्वाजायन्त एके चोभयागतः गावो जन्निरे तस्माज्जाता जावयः यत्पुरुषं यद्दुःखकतिधा व्यकल्पयन् मुखं किमस्य कौ बहुकौ रूपादौ उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः उरुतस्यत्यश्वः पद्म्याग्मो शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽजो संवर्तत पद्भ्यां भूमेर्दश तथा लोकाग्मो अकल्प्यन् वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिन्तनीरः नामानि कृत्वाभिवदानिरास्ते धाता पुरस्ताद्